चेतनाया महासागरे मानवयात्रा चिरन्तने सुदूरक्षितिजवर्ति गुह्य ज्योतिषा आहुतः सः प्रयाति तत्र ईश्वरः पूर्णता सत्यम् आनन्दः अमरता च तस्य साधनाया आदि अन्तिमं च उच्चतमलक्ष्यम्। कथं नु साध्यं तत्सर्वं मनुष्येण? प्राचीनभारतवर्षमजानात् तस्योपायम्। पुरा तस्याश्रमेषु महर्षिणां निर्देशने तज्ज्ञानं समवर्धत। सुवीरा आसन् आश्रमे परिवर्तिता बालकाः। को न जानीते नचिकेतसः कथां यः साक्षात् यमदेवं साग्रहं प्रार्थयत मृत्योर्रहस्यम्। वस्तुतो यथार्थभारतवर्षस्य परिकल्पना आश्रमविना न शक्या। अस्य देशस्य भारतमिति नामापि भरतमाश्रयते, यः स्वयम् आश्रमेषु संवर्धितः पौराणिकराजपुत्रः। वर्षाणां सहस्राणि व्यतीतानि ततः परम्। भीमभीषणा भौतिकसिद्धयो निजसन्धारणाय उच्चतरचेतनाय अभावे मानवं महाविनाशस्योपान्तमानयन्। किन्तु एवं नैव भवेत् इत्युद्घोषितं श्री अरविन्देन। अनिवार्यः मनुष्यचेतनाया विकासः। यदा भौतिकजगतो दिव्यपरमात्मतत्त्वस्य च परस्परं समावेशो भविष्यति तदा नवयुगस्योषा प्रभास्यते। श्री अरविन्दस्यायं महासन्देशो निर्गच्छति तस्याश्रमात् यो विद्यते पुदुच्चेर्यां, या खलु प्राचीना वेदपुरी अगस्त्यऋषेराश्रमभूमिः। दशाधिकोनविंशतिशततमे वत्सरे अन्तरादेशेन श्री अरविन्दोऽत्रायातः। तदा तस्य राजनैतिकगरिमा चरमशिखरे आसीत्। अत्रैव तेन पूर्णयोगोऽभ्यस्तः प्रवर्तितश्च। योगो नाम भगवता ऐक्यम्। किन्तु श्री अरविन्दस्य पूर्णयोगस्य लक्ष्यं न केवलं साधारण अज्ञानपूर्ण जागतिकचेतनाया निर्गत्य भागवतचेतनायाम् आरोहणम्, अपि तु अज्ञानमये मानसतत्त्वे प्राणे शरीरे च भगवच्चेतनाया अतिमानसशक्तेरवतारणं, तया च तेषां रूपान्तरणं, दिव्यतायाः प्रकाशनं, जडभूतत्वे दिव्यजीवनस्य सर्जनं च। विंशत्यधिकोनविंशतिशततमवर्षे श्रीमाता स्थायितया पुदुच्चेरीमागता। तस्याः सहयोगेनैवाश्रमस्यारम्भोऽभूत्। श्रीमात्रा प्रोक्तं पूजाभावेन कर्म कुर्याम, यतो हि कर्मैव शरीरस्य श्रेष्ठा भगवत्पूजा। अतः खल्वाश्रमे सहस्रद्वयोत्तरजनसमूहो विविधकर्मभिः पूजारतो गुञ्जनिव दृश्यते। तेषु केचन पुरातनधीरा वर्तमानशत्याः प्रथमदशके श्री अरविन्दस्य क्रान्तिकारिषु अग्रगण्या इतिहासनिर्मातारः। अन्ये च शतशो विकसन्तो भव्यात्मानः। किन्तु 8 वर्षीयो वा 80 वर्षीयो वा सर्वे तस्या शिशवः। 62-विंशतिशततमवर्षं यावत् अत्र दिनं प्रारभ्यते स्म श्रीमातृदर्शनेन। तस्या आशीषः प्राप्य सर्वे स्वस्वकर्मणि रता अभवन्। शिष्याः शिक्षकाश्च श्री अरविन्दान्ताराष्ट्रियशिक्षाकेन्द्रम् अगच्छन्, यत्र विशेषेण सर्वाङ्गीणशिक्षा शिष्यस्य सर्वाङ्गविकासे सहायिका भवति। शारीरशिक्षायाः विशेषमहत्त्वं, यतो हि शरीरमेव सत्ताया आधारः।
शारीरशिक्षाविभागो न केवलं पाश्चात्य-पौर्वात्य-शैलीनां समन्वयेन समवेतरूपेण व्यायामव्यवस्थां करोति, अपि तु व्यक्तिषु यथोचितं श्रेष्ठव्यायाममपि निर्दिशति। आन्तरिकप्रबोधः शिक्षाया यथार्थमुद्देश्यम्। अतः उचितमनोभावेन क्रियमाणं सर्वं कर्म शिक्षा भवितुं शक्नोति। स च मनोभावः कर्मणा भगवत्पूजा इति। यत्किमपि कर्म कोऽपि कुर्यात् पूर्णदक्षतया कुर्यात् इति प्रेरकमुद्देश्यमत्र। कर्म एव योगः। यदा मनुष्यः तद् भगवते समर्पयति अन्विष्यति च तेन आत्मनः परिपूर्णताम्। नास्ति अत्र आश्रमिकेषु कोऽपि कोटिभेदः। सर्वे हि साधकाः प्रत्येकमुपगच्छति मातरमेव निर्देशाय। सा च विगत 50 वर्षेभ्योऽधिककालात् सर्वेषां मार्गनिर्देशं कुर्वती स्वयं तिष्ठति अविश्रान्तकर्मण उच्चतमनिदर्शनमिव। आश्रमस्य विविधविभागानां कृतयो बहिर्जगति बहुशः आकाङ्क्षन्ते। अत्र मुम्बापुर्याम् आयोजितप्रदर्शन्यां दर्शकाः श्लाघन्ते तासां कलात्मकताम्। प्रतिसप्ताहं द्विवारं क्रियते आश्रमे समवेतध्यानं, परन्तु तदापि प्रत्येकसाधकस्य वर्तते स्वकीयसमयो व्यक्तिगतध्यानाय समाधेः समीपे वा अन्यत्र वा। 4 विशेषदिनानि यदा श्रीमाता सर्वेभ्यः प्रददाति दर्शनं। फेब्रुवरी मासे 21 तिथिः श्रीमातुर्जन्मदिनम्। एप्रिल् मासे 24 तिथिः श्रीमातुः स्थायीरूपेण आश्रमे आगमनस्य दिनम्। ऑगस्ट मासे 15 तिथिः श्री अरविन्दस्य जन्मदिनं। नवंबर मासे च 24 तिथिः तस्य सिद्धिदिवसः। एतेषु दिनेषु प्रायः सहस्रशो जनाः आश्रमवासिभिः सह प्रभो समाधिं परित उपविश्य ध्यायन्ते। श्री अरविन्दस्य जीवनकाले श्रीमाता सह स्वयं च पूर्वोक्त 4 दिनेषु भक्तेभ्यः आशीषो दत्ताम्। तैः सौभाग्यं प्राप्यते तदा तत्कक्षस्य दर्शनाय, यत्र 50 वर्षे डिसेम्बर मासस्य 5 दिने देहत्यागात् प्राक् श्री अरविन्दः 24 वर्षाणि न्यवसत्।
पश्यामो वयं श्रीमातरं या दर्शनदिवसे वितर्द्याम् आविर्भवति। अंधकारपूर्णशक्तीनां कुचेष्टा मध्येऽपि विराजते सात्र अशुभात् दोषाच्च विश्वं परित्रातुम् अज्ञानमय जगतः अभिशप्तम् अमङ्गलम् आनन्दमय दिव्यमङ्गले परिवर्तयितुं च। शान्तिस्तु साहं प्रविशेत् शनैर्या युद्धेन दीर्णं हृदयं नरस्य सा दानिताहं सदयौ हि यस्या हस्तौ प्रदत्तो वरमाशिषश्च। महारवे जीवनचक्रमध्ये सुविराजमाना निःशब्दताहं प्रज्ञा च साहं प्रसमीक्षते या विधानचक्रं हि भुवश्च वैश्वम्। दर्शनदिनम् अवसीयते खेलाङ्गने नमस्ग्रामेण ध्यानेन च। अत्र भित्तिरचितभारतमानचित्रस्य पुरतः श्रीमाता उपविशति स्म। श्रीअरविन्दाश्रमे कार्यं क्रियते मनुष्यस्य उच्चतरभविष्याय नवयुगस्योषः कालाय च, यदा आध्यात्मिकतया प्रबुद्धभारतवर्षं मानवमात्रस्य सत्यनियतिं प्रति सम्पूर्णमपि जगत् प्रबोधयिष्यति। नवयुगस्याविर्भावे आश्रमस्य साधकेभ्यो न केवलं युक्तचेतनाया विकासेन सहयोग आशास्यते, अपि तु महत्तरचेतनाया धारणे समर्थस्य नमनीयशरीरस्य विकासेनापि। श्री अरविन्दस्य सन्देशः सर्वान् धर्मान् जातीनां सीमाश्चातीत्य समग्रमानवजातेरर्थे। तस्याश्रमे जगतः सर्वकोणेभ्यः समागता जना वर्तन्ते। तेषां साधना खलु भगवते समर्पणेन सदभीप्सया असत्परिवर्जनार्थं सततप्रयत्नेन च। श्रीमातुः श्री अरविन्दस्य च सन्देशो बहिः प्रसारं लभते। तयोः सुगभीरजीवनदर्शनमध्येतुं श्री अरविन्द सोसैटी संस्थायाः शाखारूपेण स्वाध्यायकेन्द्राणि देशे विदेशेषु च भूरिश उद्घाट्यन्ते। श्री अरविन्दस्य देहावशेषाणां सोत्साहं भव्यस्वागतं ते उत्कलेषु केन्द्रद्वये प्रतिष्ठापनार्थं नीयन्ते। पुदुच्चेर्या समीपे ऑरोविल नाम अन्ताराष्ट्रियनगरं मानवताया ऐक्ये तस्या नूतनभविष्यस्याविर्भावे च श्री अरविन्दस्यादर्शान् चरितार्थयितुं महत्त्वपूर्णो अपूर्वप्रयोगः। पृथिव्यां कुत्रचिदेतादृशं स्थलं भवेत् यत्र सद्भावपूर्णा
अन्तराभीप्सायामास्थापूर्णा मनुष्या एकमात्रं परमस्य उच्चतमसत्यस्यैवाधिन्यं स्वीकृत्य विश्वनागरिका इव स्वतन्त्रतया निवसेयुः। श्री अरविन्दाश्रमस्तस्यैवादर्शस्य दिशायामेकः प्रयासः स्यात्। सम्प्रति सः प्रारम्भमात्रं